श्रीपञ्चदेवतास्तोत्रम्। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः। विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानानन्द सन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीय तनुन् देवान् सेवावश्यान् कृपावतः। शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये। हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु। अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः। विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानानन्द सन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीय तनुन् देवान् सेवावश्यान् कृपावतः। शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये। हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु। अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः। विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानानन्द सन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीय तनुन् देवान् सेवावश्यान् कृपावतः।
शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु। अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः। विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनुन् देवान् सेवावश्यान् कृपावतः। शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु। अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः। विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनुन् देवान् सेवावश्यान् कृपावतः। शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु। अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः। विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान्
नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरो हरे तीक्ष्ण करे गणेशे शक्तो न भेदो जगदादिहेतुषु अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरो हरे तीक्ष्ण करे गणेशे शक्तो न भेदो जगदादिहेतुषु अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरो हरे तीक्ष्ण करे गणेशे शक्तो न भेदो जगदादिहेतुषु अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान्
कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः विष्णु शम्भो शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरो हरे तीक्ष्ण करे गणेशे शक्तो न भेदो जगदादिहेतुषु अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः विष्णु शम्भो शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरो हरे तीक्ष्ण करे गणेशे शक्तो न भेदो जगदादिहेतुषु अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः विष्णु शम्भो शिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरो हरे तीक्ष्ण करे गणेशे शक्तो न भेदो जगदादिहेतुषु अधः पतत्येषु भिधां दधानो
भासन्त एवं मुनयोच्युताश्रयाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्द सन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्द सन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्द सन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः
शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु। अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः। विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनुन् देवान् सेवावश्यान् कृपावतः। शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु। अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः। विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनुन् देवान् सेवावश्यान् कृपावतः। शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु। अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः। विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान्
नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेने साम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महोज्जसः विष्णु शम्भो शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीपपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीय तनुन् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरो हरे तीक्ष्णकरे गणेशे शक्तो न भेदो जगदादिहेतुषु अधः पतत्येषु भिधां दधानो भासन्त एवं मुनयोच्युताश्रयाः श्रीपञ्चदेवतास्तोत्रम् श्रीपञ्चदेवतार्पणमस्तु ॐ श्रीपञ्चदेवताभ्यो नमः।